पदिभवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्त्वतारशृण्वन् नोतिभिः सीदशालम् श्रीमहागणाधिपतये नमः अस्य श्रीरुद्रस्य प्रस्नस्य कघोरऋषिः अनुष्टुच्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्वेषरुद्रो देवता अग्निक्रतुजरमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः नमः अग्निहोत्रात्मने अग्निहोत्रात्मनेऽङ्गुष्ठाभ्याम् नमः मयो दर्शपूर्णमासात्मने तर्जनेभ्यां नमः नमः शङ्कराय चातुर्मास्यात्मने मध्यमाभ्यान्नमः वयस्कराय न निरूढपशुबन्धात्मने अनामिकाभ्यान्नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यान्नमः शिवराय च सर्वमने करतलकरपृष्ठाभ्यान्नमः नमः शम्भवे च अग्निहात्रात्मने हृदयाय नमः मयो भवे च दर्शपोर्णमासात्मने शिरसे स्वाहा नमः शङ्कराय न चातुर्माश्रात्मने शिखायै वषट् मयस्कराय न निरूढमसुबन्धात्मनेकमरायहम् नमः शिवाय न ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट् शिवतराय च सर्वक्रत्वात्मने हस्ताय फट् भूर्भूरस्वरोमिति दिग्बन्धः ध्यानम् आपातालनभस्मन्तभुवनब्रह्माण्डमाभिस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्दामृतैः हस्तोराप्लुतमेकमीशमनिशम् रुद्रानुवाकान् जपन् जाये दीप्षितसिद्धये ध्रुवपदम् विप्रोभिषिम् चेत् शिवम् ब्रह्माण्डम् व्याप्तदेहाभसित भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदन्नहर्षाः त्र्यक्षारुद्राक्षमाला सुलितमुषशाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रलोक्तप्रकटितविभवाः प्रयच्छन्तु सौख्यम् ॐ नमो भगवते रुद्राय ॐ नम् नमस्ते रुद्रमन्यवहुतोदैषवे नमः नमस्ते अस्तु धन्वरे बाहुभ्या मदे नमः यातयिषः शिवतमा शिवम् बभूवदे धनुः शिवाशरव्या यातभदया न रुद्रमृडया यादे रुद्रशिवातनोरघोरापापकाशिनी त्वया नस्तनुपाशन्तमया गिरिशन्ताभिजाकशी यामिषम् गिरिशम् दहस्तेऽिभर्ष्यस्तवे शिवाङ्गिरित्रदाङ्गुरमाहिकुंसी पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छापदामसि यथा नः सर्वमिज्जगदक्ष्मकुम् सुमना असद अध्यवोचदधिभक्ता प्रथमो देव्याभिषक अहीगुश्च सर्वान्यम्भयम् सर्वाश्च यातु धान्यः असंयस्ताम्र अरुण उत बभ्रुः सुमङ्गलः ये चेमाकुम् हृद्रा अभितो दिक्षुश्रिता सहस्रचो वैशाकुम् येन जीमहे असंयाभसर्वदिलीलग्रीभाविलोहितः उदैनम् गोपा अदृशन्नदृशन्वृदहार्यः उदैनम् विश्वाभूतानि स धृष्टो मृदयाजिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधोये अस्य सत्त्वानोऽहन्तेभ्योकरम् नमः प्रमञ्जधन्वनस्त्वमुभयोरात्रियोर्जाम् याश्च देहस्तैलवः पराता भगवो बबा त्या स्वम् सहस्राक्षसतेषु धे निशील्यश्यानाम् मुखा शिवो नः सुमना भव विद्यन्धनः कपद्दिना विशल्यापानवाकुम्बुता अने सन्धस्येषव आभुरस्य निषङ्गधिः या हे बभूव ते धनुः तया स्मा या परिभुज नमस्ते अस्त्वायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् परिते वने परितेधम् वनो हेतिरस्माम् वृणत्वभिश्वतः अथोयुधिस्व भारे अस्मन्विधेहिताम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय प्रियम्भकाय त्रिपुरान्धकाय प्रियाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवेशे नान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय ऋषीमते पथीनां पदये नमो नमो बभृशाय पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो पतये नमो नमः नमो रुद्राय दाविने क्षेत्राणां पदये नमो नमः सूदाया हन्ताय वनानां पदये नमो नमो रोहिराय स पदये वृक्षाणां पदये नो नमो मन्त्रिणे वाणिजाय रक्षाणां पदये नो नमो भवन्तये वार्यवस्तुराय औषधीनाम् पदये नो नम भुज्येर्घोषायते भक्तीनां पदये नमो नमः ृत्स्वीताय धावधे सत्वानां मुदये नमः अस्वहमानाय निं याचन आं याचिनीनां नमो नमः नमस्कुभाय निशङ्गिणे स्तेनाम् मृदये नमो नमो निशङ्गिणेनस्तराणां पुदये नमो नमो वञ्जदेन निमृज्जने वायूनां मुदये नमो नमो निजेन देव रचनायारण्यानां पृदये नमो

यानेभ्यश्च नमो मानवस्वद्भ्यो याग्रभ्यश्च मन मानवश्चिष्टावद्भ्यश्च मान मानवस्वभाभ्य स्वादेभ्यश्चेभ्य स्वदेभ्यश्च नमो नमः व्याधिरेभ्य विविच्छन्देभ्यश्च मौन मानवमुगणाभ्यश्च कुम्भनेभ्यश्च मौन मानवा नमो भ्यश्च मानमानवान्याधपतिभ्यश्च मान मानवागणेभ्य गणपतिभ्यश्च मानमानवामिभ्यः विष्णुरूपेभ्यश्च मानवाय वा महद्भ्यः क्षुल्लकेभ्यश्च मानमानवारथिभ्येभ्यश्च मानमानमारथे नमो मानमानवस्येन श्च बालमानवारेभ्यश्च बालमानमस्तक्षब्जोणकारेभ्यश्च बालमानवद्वारेभ्यः कर्माने यष्टवान नमो नमः यष्टे न व्याधिनारे यष्टवान नमो नमः श्री कृष्ण यष्टवान मदमा मदमा मय्या यष्टरे यष्टमोन नमो नमः यष्ट समाधे यष्टवान नमो नमः भगवान श्री कृष्ण भगवान श्री राधा कृष्ण चैतन्य महाप्रभु जय नरहरि जनमोनी लक्ष्मी श्री कृष्ण के नबी मान जनमो भव करते राधा मित्र के द्वारा जिन नव सन्निहित से रास्ता है वन परिणत है कमल یات जगनिष्ठाय जनमोपयाय जाम्रजाय जनमो मध्यमाय नमो गीपाय जनमो च कन्याय च बुद्ध्याय जनमसौम्याय जन्म نویامیام گرفلیامسویا من پویا شروع پھو جنم آدھا بھلے جگفے جنم شرکا ्याय जनमो धृष्णवे जभृताय जनमो धूताय जिताय धनमो निषङ्किणे जयधिरे जनमस्मे जनमस्वायधाय जशु धन्वने जनमसृत्याय जपक्षाय जनमक्षात्याय जनेत्याय जनमसोप्याय जगस्याय धनमो द्राय जै शङ्काय जनमोऽप्याय जाभ्याय जनमो वस्याय जा वस्याय जनमो मेध्याय ज نمیاستیاست را جنم سامرا چار جنم شاید پتنحد گیم جنم اگر لوگ جنم امر جاری جنمو وکش मशंभवे जमया तमेव नमोस्तुते नमः न चंद्रमशंभवे नमः तस्मै क्षीरान्तर परे जदा हम्ते प्रशायत होयै तनोत्वाय जायत होयै याया

रामे अन्धसे नरे धान्योहिता येषाम् मृगाणामेत्म लोपो ये शाक्तिम् च नाम रामे हृद्रशिवातनोः शिवाभिस्वाह भेषिवा हृद्रस्य भेषणी दया नाम रजीवसे ्राय तमसेकभक्तिमे क्षयज्ञीरायत्वम् यथा न श्यमसद्विपदे चतुष्पदे विश्वम् पृष्टम् ग्रामे तस्मिन्ननादुरम् मृणाना रुद्रातनामयस्कृधे क्षयज्ञीराय नमसा विधेमदे जयाश्च मनुराय ये भिता तदस्याम तव मानो महान्तमुतमानो अर्भकम् मान दुःखन्तमुतमानमुक्षितम् मानाधेः माना पितरम् मोदमातरम् प्रियामानस्तनवो रुद्ररीरिषः मानसोकेतनये मान आयुष्माना घोषमानोऽश्विेषुरीरिषः वीरान्माना रुद्रभायुतोऽवधेर्हविष्मन्द्वो नमसा विधेमते गोघ्न उत पूरुषघ्नेय सुभस्मे ते अस्तु रक्षाजेव भोषधा च न सम्मयच्छद्विवर्हाः श्रुतम् कर्तस संयुवानम् मृगन्न भीममुपहत्मग्नम् मृडाज हृत्रेरुद्ध्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणाहृद्रस्य हेतुर्वृणत्वपरिद्वेषस्य दुर्मधिरघायोः अवस्थिरामघमध्यसं श्रमेण्ढ्वस्तोकायतनजाय मृडया निधृष्टमशिवदमशिवो सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचरपि नाकम् लिभ्रदागैः विकिरिदविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रकुम्हेतयोऽन्यमस्मन्निपन्तुताः सहस्राणि सहस्रधा बाहुवास्तव हेतयः तासामीशाना भगवः पराचीना मुखाकृति सहस्राणि सहस्रजो ये भद्राधिम्याम् एषा गुम्सहस्रयो जने वधन्वा निदमसि अस्मिन् महत्यर्णवे वा अधि नीलग्रीवास्यदिकण्ठाः सर्वा अधः क्षमा जलाः नीलग्रीवास्यदिकण्ठादिवगुम् हृद्रापुरस्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहि ये भूतानामधिपतया विशिधासहकभ्रिनः ये अन्नेषु विविघ्नन्ति पात्रेषु पिबतो जनान् धिरक्षय ऐलहृदायव्युधः ये तीर्थानि प्रचलन्ति श्वावन्दोनिषङ्गिणः य एतावन्दस्तभूयागुन्धस्तृ स्थिरे तेषा गुन्धः सयो हे अधन्मानिरन्मसी سپتھا नारायण नारायण कब्रत ने ने कर रहा है जान रहे है समुद्र धवे नर मध बाय द भान सुना समतना भईना सद्धाम भक्यासते के ہاں پرے تمش نا راد نندن چہ تو میں اس رایا تم اے موشن جا کن چہ بے رنجا منند بھے وشتو سدوش سئے ماں وند ونگرہ جنے پا جھرا منشٹر درے سنے د آٹمے دن شو میں بہبات میں میں مست میں مست میں میں کامستم سو مستمت میگستم پورت مت متا سپتاجمت محنت ماسمے میں آپ نے گوجوانے پریم ساما آپ ہراس میں جمےست میں گجرات میں پہلا 22 30 35 38 40 42 45 50 55 60 65 70 75 80 85 90 95 100 میں بند میں you know